मनोरथम इदमस्तीदमी मे भविष्य पुनर्धनम असौमया हता शत्रु हनिष्ये चापरानपि ईश्वरोऽहम् अम्बोगी सिद्धोऽहम् बलवान् सुखी आद्यो विजनवान्नस्मि कोऽन्योऽस्ति सुदिशो मया यक्षे दास्यासि मोदिष्य इत्यज्ञानविमोहिता अनेकचित्तविभ्रान्ता मोहजालसमावृता प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविता स्तब्धा धनमानमदान्विता चिन्ते नाम यज्ञस्ते दम्भेना विधिपूर्वकम् अहङ्कारं बलं दर्पम् कामं क्रोधं च संश्रिता मामात्परदेहेषु प्रदुष्टन्तो भसूयका तान् हनं दुषिता क्रूरान् संसारेषु नराधमान् क्षिपाम्यजस्रमसुहाना आसुरीषे स्वयोनिषु आसुरीम्योनिमापन्ना मूढा जन्मनि जन्मनि माम् प्राप्यैव कौन्तेय ततो यान्ति धमां गतिम् त्रिविधम् नरकस्येदम् द्वारम् नाशनमात्मना कामाक्रोधस्तथा लोभस्तस्मादेतत्त्रयम् त्यजेत् एतैर्विमुक्तः कौन्तेय तमो द्वारे त्रिविधनरा आचरत्यात्मना श्रेयस्ततो यान्ति धमां गतम् या शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न सा सिद्धिम् वाप्नोति न सुखम् न पराम् गतिम् तस्मात् शस्त्रम् प्रमाणम् ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तम् कर्मम् कर्तुमिहार्हसि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुन संवादे देवासुर संपद विभाग योगे नाम षोडशो अध्यायः ओम।